श्रीललिता महात्रिपुरसुन्दर्यै नमः। ॐ श्रीललिता महात्रिपुरसुन्दर्यै नमः। श्रीदुर्गा सप्तशती दशमोऽध्यायः। ॐ नमश्चण्डिकायै ॐ नमश्चण्डिकायै। ऋषिरुवाच ततः शरशतैर्देवीम् आच्छादयतसोऽसुरः। सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः। ततः शरशतैर्देवी माच्छादयतसोऽसुरः। सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः। छिन्ने धनुषि दैत्येन्द्रः तथा शक्तिमथा ददे छिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम् छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे छिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादाय शतचन्द्रञ्च भानुमत् अभ्यधावत तान् देवीम् दैत्यानामधिपेश्वरः ततः खड्गमुपादाय शतचन्द्रञ्च भानुमत् अभ्यधावत तान् देवीन् दैत्यानामधिपेश्वरः तस्यापतत एवाशु खड्गञ्चिच्छेदचण्डिका धनुर्मुक्तैः शितैर्बाणैः चर्मचार्ककरामलम् तस्यापतत एवाशु खड्गञ्चिच्छेदचण्डिका धनुर्मुक्तैश्चितैर्बाणैश्चर्मचार्ककरामलम् अश्वांश्च पातयामास रथं सारथिना सह हताश्वः स तदा दैत्यः छिन्नधन्वा विसारथिः अश्वांश्च पातयामास रथं सारथिना सह
हताश्वस्तदा दैत्यश्चिन्नधन्वाभिसारथिः हताश्वस्तदा दैत्यश्चिन्नधन्वाभिसारथिः जग्राहमुद्गरं घोरम् जग्राहमुद्गरं घोरम् अंबिका निधनोद्यतः छिच्छेदापततस्तस्य मुद्गरं निशितैश्शरैः मुद्गरं निशितैश्शरैः जग्राहमुद्गरं घोरमंबिका निधनोद्यतः जग्राहमुद्गरं घोरमंबिका निधनोद्यतः छिच्छेदापततस्तस्य मुद्गरं निशितैश्शरैः छिच्छेदापततस्तस्य मुद्गरं निशितैश्शरैः तथापि सोभ्यधावत्ताम् तथापि सोभ्यधावत्ताम् मुष्टिमुद्यम्य वेगवान् मुष्टिमुद्यम्य वेगवान् समुष्टिम् पातयामास समुष्टिम् पातयामास हृदये दैत्यपुङ्गवः हृदये दैत्यपुङ्गवः तथापि सोभ्यधावत्ताम् मुष्टिमुद्यम्य वेगवान् तथापि सोभ्यधावत्ताम् मुष्टिमुद्यम्य वेगवान् समुष्टिम् पातयामास हृदये दैत्यपुङ्गवः समुष्टिम् पातयामास हृदये दैत्यपुङ्गवः श्रीजगदम्बार्पणमस्तु श्रीजगदम्बार्पणमस्तु।